हरि ओं श्रीभगवद्गीता ध्यानश्लोकाल् पार्थाय प्रतिबोधितां भगवता ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनी अष्टादशाध्यायिनी अम्भ त्वा अम्ब त्वामनुसन्धदामि भगवद्गीते भवद्वेषिणीं भगवद्गीते भवद्वेषिणीं नमोस्तुते व्यास विशाल बुद्धि नमोस्तुते व्यास विशाल बुद्धि पुल्लारविन्दायतपत्र नेत्र नेत्र येन त्वया भारत तैलपूर्णः येन त्वया भारततैलपूर्णः प्रज्वालितोज्ञानमयः प्रदीपः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजातायन्नोत्रवेत्रैकपानये प्रपन्न ज्ञानमुद्राय कृष्णाय ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः गीतामृतदुहे नमः सर्वोपनिषदो गावः सर्वोपनिषदो गोपालनन्दनः पार्थो वत्सुक्तार्भोक्ता दुग्धं गीतामृतं महत् दुग्धं गीतामृतं महत् महत। वसुधि देवम् वसुदे वसुतं देवं कं सचाणोरमर्दनम् कं सचानोरमर्दनम् देवकी परमानन्दम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम् कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथजला भीष्मद्रोणतटा जयद्रथजला जला, जला। गान्धारनीलोत्पला गान्धारनीलोत्पला शल्यग्राहवती कृपे वहनी शल््यकराहवती कृपेन वहने कर्णेन वेलाकुला कर्णेन वेलाकुला अश्वत्थाम विकर्णघोरमकरा अश्वत्थाम विकर्णघोरमकरा दुर्योधनावर्तिनी दुर्योधनावर्तिनी सोत्थीर्ना खलु पाण्डवैरणनदी सोत्थिर्ना खलु पाण्डवैरणनदी कैवर्तकः केशवः कैवर्तकः केशवः पाराशर्यवचः सरोजममलम् र्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् गीतार्थगन्धोत्कटम् नानाख्यानकेसरं हरिकथा नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदै अहरहः लोके सज्जन षट्पदैः अहरहः पेपीयमानं मुदा पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमला भूयद्भारत पङ्कजं कलिमला भूयाद्भारत कलिमला भूयाद्भारत कलिमला प्रध्वंसि न श्रेयसे प्रध्वंसि नः श्रेयसे मूकं करोति वा करोति लङ्घयति गिरिम् पङ्गुं लङ्घयते गिरिं, गिरिं। यत्कृपातमहं वन्दे यत्कृपातमहं वन्दे परमानन्दमाधवम् परमानन्दमाधवम् यं ब्रह्मा वरुणीन्द्र रुद्र मरुतः यं ब्रह्मा स्तुः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः वेदैस्ताङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः गायन्ति तद्गतेन मनसा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः पश्यन्ते यं योगिनः यस्यान्तं न विदुस्सुरासुरगणाः यस्यान्तं न विदुस्सुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः हरि ओम्